महागणाधिपतये नमः मम महा। वक्त्रे सरस्वती तिष्ठति कटाक्षसर्पकौ करवयावस्तुति कामाक्षिघोरभवरोगचिकेत्सनार्थम् अभ्यभ्यदेसिकटाक्षभिप्रसादाति का तत्रापि देवी लभते सुकृति कदाचि तत्यन्तदुर्लभमपाङ्गमघोषदन्ति कामाक्षिदेशिककृपां का कुरमाश्रयन्तु नानाथको नियमनासितपासस्कन्दाः वासालयम् तव कटाक्षममुं महान्तो लब्दा सुखं समधियो विचरन्ति लोके सपूत संलपितसंभृतमुग्धासं क्रीडानुरागसहचारि विलोकनन्ति कामाक्षि कामपरिपन्थिनि मारवीरम् साम्राजविभ्रमदशां प्रकटीकरोति कामाक्षिविभ्रमपलैकनितिविराया भ्रुवल्ली चापकुटिलीकृतमेव चित्रम् स्वातीनतां तव विना यससां कमोले रङ्गाधराजसुकलाभमपाङ्गवीरः कामापुरैकनिलयस्तव दृष्टिपातः कामाक्षिभक्तमनसां प्रदधाति कामा स्वयमपि प्रकटीकरोति वैराव्यमेव कदमेश महामुनीनां काला कलहायते ते कामाक्षि कालिममधेन सदा कटाक्षः चित्रं तदापि नितरामं मेव दृष्ट्वा सोकण्डयैव रमते किलकण्डः कामाक्षि मन्मधरिपुं प्रतिमारतापः कारजलदागमेन नृत्यम् दिष्टर्म कञ्चुकिकुलं कबलीकरोति श्रमे च करुचिस्त्वदपाङ्गेकी कामाक्षि मन्मधरि पोरव लोकनेषु कान्तं पयोजमिव तावकमक्षिपातम् प्रेमागमो दिवसवत्रिक चीकरोति लर्जाभरो रजिनिवन्मुक्लीकरोहि मू कोविरञ्चति परं पुरुष कुरूपः। कन्दर्पतित्रिधसराजति किं पचमि कामाक्षि केवलमुपक्रमकालये वा लीलातरङ्गितकटाक्षरुचक्षणं ते नीलालका मधुरकन्द्रन्ति मनोप्रणा सा മുക്തജപന്ധവി കാരുണ്യംബ മകരന്ത കാമ കോട്ടി മേപേവ വിലോചനത്തെ आकाञ्यमानफलदानविचक्षणाया कामाक्षि तावकटाक्षक कामदेनो सन्तत एव कथमम्ब विमुक्तपाशं बन्दास्तुतं तनुभृतः पशुतां त्यजन्ति संसारघर्मपरितापजुषा नराणां कामाक्षि शीतलतराणि तवेक्षितानि चन्द्रातपङ्क्तिघनचन्दनकर्धमन्ति मुक्ता गुणन्ति हिमवारिनिषेचनन्ति प्रेमाम्बुरासि सततस्निपितानि चित्रं कामाक्षितावककटाक्षनिरीक्षणानि सन् दुः मारद्रुहो मनसि मन्मदचित्रभामि कालाञ्जन प्रतिभटं कमनीयकान्त्या कन्दर्पतन्त्रकलया कलितानुभावं काञ्चीविहाररसिके कलुषाति कल्लोलयस्वमहिते, कल्लोलयस्वमयिते करुणाकटाक्षम् क्रान्तेन मन्मदमधेन विमोक्यमानम् स्वान्तेन चूततरुमूलकतस्य पुंसः कान्तेन किञ्चिदवलोकलोचनस्यान्तेन मां जननि काञ्चीपुरी विदुषि माक्षि केऽपि सुजनास्तदपाङ्गसङ्गे कण्ठेन कन्दलितकालिमसम्प्रधाय वृत्तं सकल्पितचकोरुकुटुम्ब पोषा न तन्दिवप्रसभवभूल नयना भवन्ति ीरोपलप्रसवकान्तिनिदर्शनेन कारुण्यविभ्रमजुषातवीक्षणेन कामाक्षि कर्म जल देहि कलसीसुतेन पासत्रयाद्वयममि

किमु कुतासेन सङ्गहीनः कामाक्षि नेत्ररुचिरीमकन्दलीते कामाक्षि बीजाय विभ्रममघोदय भूमिताय खन्दर्पदर्प पुनरद्धुवसिद्धिताय कल्याणदाय तव देवि धृगञ्चलाय धर्पा कुरो विन्ताम्बुरो विहलितोत्पलचातुरीणाम् दीपाकुरो भवतमिस्रकदम्बकानां कामाक्षि पालयतु कैवल्यदिव्यमणिरोहण कैवल्यदिव्यमणिरोहणपर्वतेः कारुण्यनिर्गरपयः कृतमज्जनेभ्यः कामाक्षि किं करितसैकरमालसेव्यः तेभ्यो नमोऽस्तु तव वीक्षणविभ्रमेभ्यः अल्पीयते वनवमुत्पलमं ीनस्य वासरणिरम्बुरः च पिम्बा धूरे मृगीतसमर्चसमर्चलं च कामाक्षिरीक्षणरुचो तव तर्कया मिश्रीभवत्करलपङ्क्तिलशाङ्करोर सीमा गुणे किमपि रिङ्गणमादधा नेलावधूतललितश्रवणोत्पलोऽसौ कामाक्षि भाल इवराजति ते चूताटवीशुबुधकोकिललायमानम् मा वीरसं परिमलं च निरर्कलं ते कामाक्षिवीक्षणविश्लासव सन्तलक्ष्मी कूलाङ्कषं वितनुते करुणाम्भुवशी सा स्वतं सुकृतिनः सुलभं प्रवाहम् तुच्छीकरोति यमुनाम्भूतरङ्गभङ्गी कामाक्षि किं तव कटाक्षमहाम्बुवाः जागर्ति देवि करुणा सुखसुन्दरी टङ्करत्नरुचिधाडिमकण्ठशोभे कामाक्षि निर्भरकटाक्षमरीचिपुञ्जः माहेन्द्रनीलमणिपञ्जर्मध्यभागे कामाक्षि सत्कवलयस्य स सुधाक्रामति श्रुतिमसौ तव दृष्टिपातः किञ्चस्फुटं कुटिला किञ्चस्फुटं कुटिलतां प्रकटीकरोति ब्रूवल्लरी परितस् ब्रूवल्लरी परचितस्य फलं किमेतत् येषा कवाक्षि सुषमा विषमायुधस्य नाराजवर्षलहरि नगराजकन्ये ना सङ्के करोति स तधा कृधिैर्यमुद्रा श्रीकामकोटि यदसौ शिशिरां सुमौले बाणेन पुष्पतनुषपरिकल्प्यमानम् त्राणेन भर्तमनसा करुणाकरेण कोणेन कोमलदृशस्तव कोमलत्रुसस्तव कोटी सोणेन सोषयसि मम शोकसिन्धुम् सो मारद्रुहामुपुटसीमनि लायमाने मन्दाकिनीपयसि ते कुटिलं चरिष्णुः कामाक्षिकोपरपसाद्वल मानमीनम् सन्देकमं पुरयति क्षणभक्षिता कामाक्षिसम्फलितमौक्तिककुण्डलां सुञ्चित्स्मतश्रवणाचरामरचातुरीकः कामाक्षि संवलितमौक्तिककुण्डलां सुचस्मितश्रवणचामरचातुरीका स्तम्भे निरन्तरमपाङ्गमये भवत्या भक्तश्च कास्ति मकरध्वज यावत्कटाक्षरजनी समयागमस्ते कामाक्षिता वजिरान्नमतात्मराणा आविर्भवत्यमृतधीधीतिबिम्बमम्ब संविमयं हृदय पूर्वगिरीन्द्रशृङ्गी विकटि विटपीव भवत्कटाक्षो दिक्सु समस्तविभवं नमतां नराणां भृङ्गस्य नीलनलिनस्य च कान्तिसम्पम् सर्वस्वमेव हरतीति परं विचित्रम् अङ्कातभक्तरसमप्रसरविवेकम् अत्यन्तगर्वमनधीतसमस्तशास्त्रम् अप्रातसत्यमसमीपगतं च मुक्तेः कामाक्षि नैव तव काक्षितदृष्टिपातः अत्यन्तशीतलमनर्कलकर्म सुलभं सुमनो सुमनोपयेतत् पीयूषमेव तव वीक्षणमम्ब किन्तु कामाक्षि लीलमिदमित्यमेव भेदः पातेन लोचनरुचेस्तव कामकोटी पोतेन पातकपयोधिभक्त्या का तुणां पोतेन तेन नवकाञ्चन कुण्डलांसु ीतेन सीतलयभूधरकन्यके माम् ॐ सर्वं श्रीकृष्णार्पणं भगवतार्पणं ब्रह्मार्पणम् ईश्वरार्पणमस्तु हरिः ॐ